गायन्ति देवाः किल गीतकानि धन्यास्तुते भारत भूमि भागे। स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। अयि धन्याः भारत भूमि भागिनः वार्तावलीं वीक्षमाणाः वार्तावलीगणाः सन्नमनं सानन्दञ्च अत्र उपस्थितः अहमस्मि गवीषद् द्विवेदी। वार्तावलीं प्रति सक्तमानसेभ्यः प्रियेभ्यः वीक्षकेभ्यः मम पक्षतः अपि अस्तु सहर्षम् अभिवन्दनम्। अहमस्मि लता। दर्शकाः, धन्या अस्ति अस्मदीया भारतभूमिः, धन्याः च स्मः वयं भारतवासिनः अपि, यत्र सम्पूर्णमपि साहित्यं सकलविधाम् उत्कर्षताम् एव ख्यापयति। बहु सम्यक्। दर्शकाः, अस्माकम् अद्यतनं सुभाषितमपि कथञ्चित् उत्कर्षताख्यापकम् एव विचारं प्रस्तौति। श्रूयतां तावत् शिक्षाबोधकं सुभाषितम् एतत्। विद्या वितर्को विज्ञानम् स्मृतिः तत्परता क्रिया यस्य एते षड्गुणास्तस्य नासाध्यमतिवर्तते। विद्या, तर्क शक्ति, विज्ञान, स्मृति शक्ति, तत्परता और कार्यशीलता, ये 6 जिसके पास हैं उसके लिए कुछ भी असाध्य नहीं। Nothing is impossible for one who has these 6 qualities: knowledge, logic, science, memory, promptness, and activity. सुष्ठु ख्यापितं सुभाषितं साम्प्रतम् अग्रे वर्धामहे, अथ समुत्कर्षे कथञ्चित् संलग्नं श्रमं समीक्षामहे। नूनमेव देशस्य उत्कर्षाय उद्यमशीलाः दर्शकाः अवश्यम् अवधारयन्तु अत्र आसप्ताहं संकलिताः देश-विदेशस्य विकासभूताः प्रवाहिवार्ताः। दिल्ल्याः भारतमण्डपम् इत्यत्र प्रवर्तमानं भारतीय जनता पार्टी दलस्य द्विदिवसीयम् अधिवेशनं लोकसभा निर्वाचनसज्जतायै प्रवर्तमाना चर्चा। दलाध्यक्षः JP नड्डा अधिवेशनम् एतत् उदघाटयत्। प्रधानमन्त्रिणा मोदिना अपि कार्यकर्तृभ्यः श्रावितः जयमन्त्रः। प्रधानमन्त्री नरेन्द्र मोदी हरियाणा राज्याय प्रायः 10,000,000,000 विकासपरियोजनाः उपायनीकृतवान्। गुरुग्राम मेट्रो, एम्स रेवाड़ी इत्येते समेत्य अनेकासां परियोजनानां शुभारम्भः। तत्र असौ उक्तवान् यत् विकसितभारतस्य निर्माणाय हरियाणा राज्यस्य विकासः अस्ति अत्यावश्यकः। सहैव राजस्थानराज्ये अपि 17,000,000,000,000 विकासपरियोजनाः उद्घाटितवान् प्रधानमन्त्री। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः दृश्यश्रव्यमाध्यमेन राउज एवेन्यू न्यायालये अभवत् उपस्थितः। सः उक्तवान् ऐषमः वित्तसङ्कल्पनासत्रस्य कारणेन व्यक्तिगतरूपेण उपस्थातुं न शक्तवान्। न्यायालयेन वादश्रवणं मार्चमासस्य 16 दिनाङ्कं यावत् स्थगितं कृतम्। पश्चिमबङ्गालराज्यस्य सन्देशखाली हिंसा प्रकरणम् अधुना उच्चतमन्यायालयं यावत् प्राप्तम्। वस्तुतः उच्चतमन्यायालयस्य अधिवक्त्रा अलख आलोक श्रीवास्तव इत्यनेन स्वीयायां जनहितयाचिकायाम् उच्चतमन्यायालये यथाशीघ्रं वादश्रवणाय अभियाचितमासीत्। यदाधारेण भारतीयेन मुख्यन्यायाधीशेन कथितं यत् याचिकाम् अवलोक्य एव वादश्रवणाय दिनाङ्कनिश्चयं करिष्यामः इति। दिल्लीं प्रति आगन्तुं कृषकाणां प्रयासः हरियाणारक्षिबलेन अर्धसैन्यबलेन च विफलीकृतः। केन्द्रप्रशासनस्य कृषकसङ्घटनानां च मिथः चतुर्थचक्रीया वार्ता रविवासरे सायं 6 चण्डीगढस्थाने भवेत्। शम्भूसीमायां तावत् नियुक्तस्य आरक्षिणः हीरालालस्य हृदयाघातेन अभवत् मृत्युः। रशिया देशस्य राष्ट्रपतिः व्लादिमीर पुतिन मॉस्को फोरम इत्यत्र स्वीये सम्बोधने उक्तवान् यत् रशिया देशः कर्करोगाय सूच्यौषधिनिर्माणक्रमे सवेगं कार्यरतः अस्ति। शीघ्रमेव च रशिया देशः विश्वाय कर्करोगसूच्यौषधिं प्रदीयात्। असौ सूचितवान् यत् तदीयाः वैज्ञानिकाः सूच्यौषधिनिर्माणक्रमस्य अन्तिमे चरणे सन्ति। भारत इंग्लैंड दलयोः मिथः पञ्चस्पर्धायुतायां निकषक्रीडाशृङ्खलायां तृतीया निकषस्पर्धा राजकोट क्रीडाङ्गणे प्रवर्तमाना। एतावता भारतदलेन एका, इंग्लैंडदलेन च एका स्पर्धा जिता। स्पर्धायाः प्रथमपाल्यां भारतेन कृतं भद्रं प्रदर्शनम्। उभे अपि दले भद्रतमं प्रदर्शयितुं प्रयतमाने। अहो,
प्रवाहि वार्ताः तु भारतीय सत्पुरुषाणां माहात्म्यगाथाम् अथ भारतस्य गौरवप्रसारे तेषां योगदानम् अपि वर्णयन्ति। एतदेव सत्यं भोः, सत्पुरुषाणां तपोबलेन एव विश्ववारा प्रथमा सनातन संस्कृतिः साम्प्रतमपि अधिजगत् कीर्तिं तनोति। अस्तु, मन्ये भवती सद्यः एव संयुक्तारबामीराते समारब्धस्य ऐतिहासिकस्य स्वामिनारायण मन्दिरस्य उद्घाटन विषये वक्तुम् ईहते। सर्वथा सम्यक् अनुमानं भवदीयम्। भारतात् बहिः स्वामिनारायण मन्दिरस्य स्थापना विषये अवगन्तुं तु नूनमेव वीक्षकाः अपि भवेयुः समुत्सुकाः। तर्हि दर्शकाः अविलम्बं सगौरवं पश्यन्तु नूतनं स्वामिनारायण मन्दिर स्थापना विषयकं वृत्तं हि एतत्। हरिः ओम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरो। सकलविधं प्राणिमात्रहितचिन्तनं धारयन्त्या विविध विद्या विज्ञान संभृतया भारतीय सनातन संस्कृत्या सम्पूर्णमपि विश्वं परिपोषितम् इति तु सुप्रसिद्धमेव। शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः। एतदेव पुनरपि सकलेन विश्वेन अपि नयनगोचरीकृतं संयुक्तारबामीरातस्य अबुधाबी इति स्थले। यत्र प्रायः 27 प्रहलपरिमिते भूमिभागे नवनिर्मितं प्रथमं तावत् स्वामिनारायण मन्दिरं प्रधानमन्त्री नरेन्द्र मोदी सद्यः एव सवैभवं समुद्घाटितवान्। हिन्दुमन्दिरस्य उद्घाटनम् अहं करोमि। स्वामिनारायण मन्दिरस्य उद्घाटनानन्तरं प्रधानमन्त्री नरेन्द्र मोदी तत्र अनुष्ठिते विशेष पूजा विधौ अपि सहभागितां समाचरितवान्। एकं सत् विप्रा बहुधा वदन्ति समानो मंत्रः समिति समानी समानं मनः सह चित्रम एषां सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः इत्यादयः उद्घोषाः नूनं भारतीयां संस्कृतिं भारतीयम् आस्था विश्वासपरं संकल्पं च सम्पोषयन्ति। मानवैकता प्रतीकभूताः एव एते विचाराः भारतीयाध्यात्ममूलभावाः सन्ति। समेषां सुखं समेषां सुस्वास्थ्यं समेषामेव हितकामनादिसम्भृतानां सनातनसंस्कृतशिक्षापराणां सङ्कल्पानां केन्द्रभूतत्वं हि परिभावयन्ति वस्तुतः अस्माकं मन्दिराणि। मन्दिरेषु सहैव उच्चारिताः मन्त्रभागाः ऋचाः वा अस्मासु भारतीयसंस्कृतेः एकत्वमूलकं भावं भरन्ति इति उक्तवान् प्रधानमन्त्री नरेन्द्र मोदी अपि। शान्तिरेव शान्तिः सामा शान्तिरेधि। वेद की जिन ऋचाओं का पाठ होता है वो हमें सिखाती हैं वसुधैव कुटुम्बकम, अर्थात पूरी पृथ्वी ही हमारा परिवार है। वेदाः अस्मभ्यं सम्मिल्य सञ्चरणं शिक्षयन्ति। अथ एतानि एव सम्मेलनपराणि चिन्तनानि मन्दिरेषु अपि भवन्ति उत्कीर्णानि। एतस्मिन् मन्दिरे उत्कीर्णाः प्रेम्णः अध्यात्मस्य अहिंसायाः सहिष्णुतायाः विश्वबन्धुत्वस्य च वैदिकपौराणिककालकथाः नूनं भारतीयां संस्कृतिम् इतोपि समृद्धिं प्रति प्रापयिष्यन्ति।
BAPS इति संस्थाद्वारा निर्मिते एतस्मिन् स्वामिनारायणमन्दिरे एकतः तु गङ्गा-यमुना-नद्योः पवित्रं जलं स्थापितमस्ति। अन्तः सलिला सरस्वती-धारा प्रतिकृतिः अपि उत्कीर्णा अस्ति। मन्दिरपरिसरे बन्धुत्व-समभावैकता प्रतीकभूता एका भित्तिः अपि अस्ति निर्मिता। प्रधानमन्त्री नरेन्द्र मोदी तत्र वसुधैव कुटुम्बकम् इत्याख्यं विश्वबन्धुत्वसन्देशं प्रस्तरे स्वीयहस्तेन समङ्कितवान्। नूनं हि एतत् मन्दिरं शान्तिसहयोगसमभावकल्याणपरं भारतीयसनातनसन्देशं सकले अपि विश्वे प्रसारयिष्यति। अथ न केवलम् उपासनास्थलमेतत् प्रत्युत मानवतायाः समन्वितरिक्थमूल्यानां प्रतीकभूतमेतत् सिद्धेत्। मानवता के घोर शिखर को कोटि कोटि वंदन। स्वामी को वंदन, महंत स्वामी जी को वंदन। सत्याहिंसा गुणैः श्रेष्ठा विश्व बंधुत्व शिक्षिका विश्व शांति सुखाधात्री भारतीया ही संस्कृतिः। सत्यं विश्व शांति सुखाधात्री भारतीया संस्कृतिः सकले अपि विश्वे भारतमिव भाति। तत्तु समुचितमेव वदति, परम् अत्र भारतीयानाम् उत सनातन संस्कृतेः समाराधकानाम् अस्ति अतीव महत्वास्पदा भूमिका इत्यपि अस्माभिः अवधेयम्। सत्यम् अवश्यमेव। नूनमेव तार्किकं ब्रूते। तेषु एव सनातन संस्कृतेः समुन्नायकेषु अग्रगण्यः स्वामी नारायण संप्रदायस्य स्वामी अद्य अस्माभिः सह विशिष्ट संवादार्थम् अस्ति उपस्थितः। चलामः तावत् जानीमः च स्वामीवर्यस्य विचारान्। स्वामिनारायण संस्था संबद्धाय प्रथित विदुषे संस्कृत शिरोमणये अत्र भवते धीमते स्वामी भद्रेश वर्याय नमः। स्वागतं च अस्ति वार्तावल्याम्। नमो नमः, नमो नमः, धन्यवादः। स्वामीवर्य अचिरादेव स्वामिनारायण संस्थया अक्षरधाम मन्दिरं मिडिल ईस्ट नाम वस्तुतः UAE इत्यत्र निर्मितमस्ति। कथमिव वस्तुतः तत्रत्यम् अनुभवं भवान् तत्र विशदयितुम् अर्हति यत् मन्दिरस्य यद् निर्माणमस्ति तत् तस्मिन् देशे कथमिव जातम्? भारतात् बहिः अस्माकं भारतीयाः निवसन्ति। ते भारतीयाः इच्छन्ति यत् अस्माकं परम्परायाः रक्षणं भवेत्, संस्काराणां रक्षणं भवेत्। अतः अत्र प्रमुखस्वामी महाराजाः बहु वर्षेभ्यः पूर्वं ते अत्र आगताः आसन्। तैः एव अस्यां भूमौ मन्दिरं स्यात्, अस्माकं वैदिकीं संस्कृतिम् अनुसृत्य मन्दिरं भवेत् इति तेषां मनीषा आसीत्। तैः प्रार्थना अपि कृता आसीत्। सङ्कल्पः स्पष्टरीत्या स्फुटमेव तैः प्रकटितः आसीत्। अतः तेषां सङ्कल्पेन तदनन्तरं बहुतैः विचरणं कृतं, गृहात् गृहं ते गताः। अत्र ये अस्माकं भारतीयाः निवसन्ति तेषां पीडां ते जानन्ति, तेषाम् इच्छां ते जानन्ति। तेषां यद्यपि ते उद्योगार्थम् अत्र समागताः, किन्तु अस्माकं भारतीयानां स्वभावः यद् अस्माकं संस्काराणां रक्षणं भवेत् इति सर्वेषाम् इच्छा वर्तते। अतः तेषां सन्ततौ अपि संस्काराणां रक्षा भवेत् इति तेषाम् इच्छा आसीत्। ताम् इच्छां प्रमुखस्वामी महाराजाः ज्ञातवन्तः। तदर्थं प्रकटितव्यम् इति तेषां मनीषा। तदधिकृत्य तैः सङ्कल्पः कृतः यद् अत्र भव्यं मन्दिरं भवेत्, वैदिकं मन्दिरं भवेत्, परम्परानुसारं मन्दिरं भवेत्। तदनन्तरं महन्तस्वामी महाराजैः प्रयतितम् इदं च मन्दिरं जातम् इति आनन्दस्य विषयः। एवं वस्तुतः प्रधानमन्त्रिणा अपि बहु किमपि तत्र निर्माणात् पूर्वं परिभावितं। वस्तुतः अहं ज्ञातुकामः यत् नाम तस्य महोदयस्य प्रधानमन्त्रिणः कथमिव संयोगः जातः, कथमिव अनुभवं भवान् तत्र विशदयितुम् अर्हति अस्यां नाम वार्तावल्याम्? भारतीयानां यद् वर्तनमस्ति अत्र तद्विषये अत्रत्यानां प्रशासकानां मनसि कापि शङ्का नास्ति।
भारतीयाः जनाः सम्यक् स्वकीयं कार्यं कुर्वन्ति इति तेषां दृढविश्वासः। तदनन्तरं प्रधानमन्त्रिभिः अयं प्रस्तावः प्रदत्तः। तुरन्तमेव तृतीयो यः राजा वर्तते तेन अयं प्रस्तावः स्वीकृतः। तदनन्तरं कथं मन्दिरनिर्माणं कर्तव्यम् इति कृत्वा अत्र भाग्येन स्वामिनारायण सम्प्रदायस्य BAPS स्वामिनारायण संस्थायाः योगेन इदं मन्दिरं जातम्। अतः बहु प्रयत्नः वर्तते अस्माकं प्रधानमन्त्रिणाम्, एवम् अत्रत्यो यो राजा वर्तते तस्यापि बहु अत्र योगदानम् अस्ति इति तु सर्वसाक्षिकम्। वस्तुतः एषु दिवसेषु मन्दिराणां चर्चा अधिका जायमाना अस्ति। यथा राममन्दिरस्य माहात्म्यं वस्तुतः कः न जानीयात्, तद्वदेव तत्र नाम संयुक्त अरब अमीरात देशे मन्दिरस्य निर्माणं यत् जातं तस्य सांस्कृतिकम् अथवा आध्यात्मिकं किं महत्त्वं भवान् विशदयितुम् अर्हति? वसुधैव कुटुम्बकम् इति यदि भावम् अङ्गीकुर्मः एवं यदि। मन्दिरमाध्यमेन संस्कृतेः रक्षणं भवति। एवं च मन्दिरं भगवद्धाम इत्युच्यते। तत्र पदमिति शब्दः कठोपनिषद् प्रयुक्तः। सर्वे वेदा यत् पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदम्। पदम् इत्युक्ते स्थानं, भगवतः निवासस्थानं। संग्रहेण ब्रवीमि ओम इत्येतत् एतद्देवाक्षरं ब्रह्म एतद्देवाक्षरं परम् इत्यादि रीत्या भगवद्धाम अक्षरं धाम अविनाशी तत् धाम वर्तते इति स्पष्टम् अस्माकं संस्कृतौ उक्तमस्ति। भगवद्गीतायामपि यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः इत्यादि शब्दैः भगवद्धाम्नः निरूपणं कृतं। भगवद्धाम इत्युक्ते एकः अस्माकं विचारः यत् गन्तव्यं स्थानं यद् गत्वा न निवर्तन्ते इति, किन्तु अत्रापि तादृशं धाम भवेत् येन संस्काराणां रक्षा भवेत्, भक्तिमार्गस्य रक्षा भवेत्, ज्ञानमार्गस्य रक्षा भवेत्, नियमधर्म वैदिकधर्माणां रक्षा भवेत् इति कृत्वा सांस्कृतिकं महत्त्वम् एवं आध्यात्मिकमपि महत्त्वम् अस्ति। एतत् सर्वं मनसि निधाय महन्त स्वामी महाराजैः इदं मन्दिरं निर्मितम्। एवं वस्तुतः अध्यात्मदृशा मन्दिराणां माहात्म्यम् अस्ति इति तु नाम सनातनरागी अथ संस्कृतानुरागी जानाति एव। तथापि वस्तुतः वास्तुशास्त्रानुसारमपि मन्दिराणां महत्त्वं भवति। तर्हि वास्तुशास्त्रानुसारं यद् महत्त्वम् अस्ति तद् प्रायशः अल्पाः जनाः एतस्मिन् विषये जानन्ति। भवान् कृपया नाम विशदय्य अत्र किमपि प्रतिपादयतु। यदा अत्रत्य सर्वकारेण भूमेः प्रदानं कृतं तदनन्तरं याः ये विधयः सन्ति अस्माकं भारतीय विधिशास्त्रेषु वास्तुशास्त्रम् अनुसृत्य ये विधयः कर्तव्याः भवन्ति ते सर्वेपि विधयः अत्र कृताः। एवं निष्णातैः सह वार्तालापः कृतः। ते अत्र आनीताः। प्रप्रथमतः भूमेः तत्र पवित्रता आनीता वैदिक मन्त्रैः सह। तदनन्तरं दिशादि आनुकूल्यम् अस्माभिः भवन्तः जानन्ति, सर्वे जानन्ति अस्माकं भारतवर्षे वास्तुशास्त्रे पवनस्य वायोः दिशा प्रकाशस्य यथा आनुकूल्यं प्रकाशबाहुल्यं वायोः बाहुल्यं येन परिसरः स्वच्छः भवेत् तत् सर्वम् आकलय्य सर्वं विचार्य वास्तुशास्त्र नियमानुसारेण निष्णातैः सह पुनः पुनः चर्चया इदं सर्वं कृतम्। अथ च न केवलं वास्तुशास्त्र नियमः किन्तु ज्योतिषशास्त्राणां नियमाः सन्ति तेषामपि अत्र सम्यक्तया परिपालनं कृतं। शिल्पशास्त्राणां ये नियमाः सन्ति अस्माकं तेषामपि सम्पूर्णतया अत्र अनुसरणं कृतमस्ति। एवं वास्तुशास्त्रदृष्ट्या वा ज्योतिषशास्त्रदृष्ट्या वा मूर्तिप्रतिष्ठायाः ये अस्माकं विधयः सन्ति वैदिकाः विधयः तां सर्वाम् अपि पद्धतिम् अनुसृत्य अस्य मन्दिरस्य निर्माणं जातम्। अतः सर्वेषाम् आनन्दः, अत्रत्यानामपि आनन्दः। तैः दृष्टं, साक्षात् दृष्टं यथा प्रथमशिलायाः स्थापनं, भूमेः पूजनं, भूमेः पवित्रीकरणं, मार्जनम् इत्यादिकम् अस्माकं विधयः भवन्ति खलु। तदनन्तरं याः मूर्तयः सन्ति अत्र ताः मूर्तयः यदत्र आगताः
तदापि सर्वाः वैदिक्यः अस्माभिः ये नियमाः तेषां पालनं कृतं, पंडिताः अत्र समागताः, एवं सम्यक्तया वयं वक्तुं शक्नुमः यत् वैदिक मार्गम् अनुसृत्य इदं मन्दिरं निर्मितं। मम तदा आनन्दः जातः यदा कानिचन दिनानि पूर्वं यदा मया वैदिक मन्त्राणां घोषः अत्र श्रुतः। वस्तुतः अहं बहिः आसम्, अन्तः अहं किन्तु दूरतः मया वैदिक मन्त्राणां ध्वनिः, तत्र स्वरपाठः, सामवेदस्य पाठः, कृष्णयजुर्वेदस्य पाठः, शुक्लयजुर्वेदस्य पाठः, तत्र महान् घोषः आसीत्। तदा आनन्दः जातः अस्यां भूमौ। सत्यं। वस्तुतः स्वामीवर्य, अस्माभिः दृष्टं यत् प्रधानमन्त्रीवर्यः प्रस्तरे स्वीयहस्तेन तत्र किमपि उट्टङ्कितवान्। सः कः विधिः आसीत् वा अथवा किमपि तत्र भविष्येपि स्मरणं स्यात्, एवं विधं किमपि आसीत् वा, तद्विषये कृपया विज्ञापयतु। प्रधानमन्त्रिणाम् अस्माकं गुरुवर्यैः प्रमुखस्वामी महाराजैः सह एवं इदानीन्तनाः ये गुरवः सन्ति महंत स्वामीजी महाराजैः सह गाढः सम्बन्धः वर्तते, आध्यात्मिकः सम्बन्धः। अतः अस्माकं संस्कृतेः अयं विचारः वसुधैव कुटुम्बकम् इति, अस्माकं भारतीय संस्कृतेः अयं विचारः। तं विचारम् अनुसृत्य इदं मन्दिरमपि निर्मितं महंत स्वामी महाराजैः वसुधैव कुटुम्बकम् इति स्पष्टः अयं विचारः अत्र दृश्यते। अत्रत्येन राज्ञा इयं भूमिः दत्ता, अस्माभिः भारतैः मन्दिरं विरचितम् इति अत्र संवादः द्रष्टुं शक्यते, संवादिता अपि द्रष्टुं शक्यते। किन्तु अस्माकं संस्कृतौ अयं विचारः वसुधैव कुटुम्बकम् इति तु प्राचीनकालतः वैदिकसंस्कृतौ अपि अस्ति एव, तस्यैव इदं प्रदर्शनम्। अतः वसुधैव कुटुम्बकम् इति वाक्यं तत्र उट्टङ्कितम् अस्ति। एवं प्रधानमन्त्रिणः यदा समागताः तेषां मनसि अपि अयमेव अस्माकं संस्कृतेः विचारः आसीत्, अतः उट्टङ्कनं तैरपि कृतं। वसुधैव कुटुम्बकम् इति यः सन्देशः, अयं सन्देशः भारतस्य सन्देशः, अयं सन्देशः सनातनः सन्देशः, न तु केवलम् इदानीमेव अयं सन्देशः प्रदत्तः। इदानीं तु प्राचीनकालतः सन्देशः भारतदेशेन अस्माकं ऋषिभिः, अस्माकं मनीषिभिः, अस्माकं शास्त्रैः अयं वसुधैव कुटुम्बकम् इति सन्देशः, यत्र विश्वं भवति एकनीडम् इति अस्माकं वाक्यमस्ति खलु। श्रीमद्भगवद्गीतायाम् उक्तम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च इति भारतदेशेन प्रदत्तानि वाक्यानि, भारतदेशेन प्रदत्ताः उपदेशाः, तम् अनुसृत्य इदं वाक्यम् आसीत्। तत्र उट्टङ्कनं प्रधानमन्त्रिभिः कृतम्। तावत् अत्र भवता वार्तावल्यै नाम अमूल्यः समयः अस्मदर्थं वस्तुतः निष्कासितः, तदर्थम् अत्र भवते अहं पुनरपि नमः करोमि, वस्तुतः नमः पुरस्करोमि च। धन्यवादाः। ममापि महद्भाग्यम्। अत्र ऐतिहासिके कार्ये अहम् अबुधाबी नगरे अस्मि, एवं वार्तावल्याम् अहम् आहूतः। नमो नमः। दर्शकाः, संगीतं विना संस्कृतिः, संस्कृतं साहित्यं वा नैव प्राप्नोति पूर्णताम्। अतः अधुना सुमधुरं संगीतमिदं कर्णगोचरी कुर्वन्तु तत्र भवन्तः। प्रथमं भारतीनां, द्वितीयं च सरस्वती। प्रथमं भारतीनां, द्वितीयं च सरस्वती, तृतीयं शारदा देवी, चतुर्थं हंसवाहिनी। प्रथमं भारती नाम।
दर्शकाः संस्कृत संस्कृति संगीत समन्वितं च एतं कार्यक्रमं कथमिव अनुभवन्ति भवन्तः इति अवश्यं लिखन्तु अत्र प्रदर्शिते संकेते। अर्धहोरावधिकः कार्यक्रमः एषः अधुना अवसानकालम् उद्घोषयति, अतः समयबद्धाः वयम् अत्रैव विरमामः। अग्रिमे सप्ताहे एतस्मिन्नेव काले एतस्मिन्नेव स्थाने नूतनम् अङ्कं समादाय पुनः मेलिष्यामः। संस्कृतं संस्कृतेर्मूलं ज्ञान विज्ञान वारिधिः वेद तत्त्वार्थ संजुष्टं लोकालोककरं शिवम् इत्येवमस्तु। नमो नमः।